अथ पुरुषवर्णनं षष्ठम्। ज्योतिश्चूडालमौलिस्त्रिनयनवदन षोडशोत्तुङ्गबाहुः प्रत्यालीढेन तिष्ठन् प्रणवस शधराधार षट्कोणवर्ती निस्सीमेन स्वधाम्ना निखिलमपि जगत्क्षेमवन्निर्मिमाणः भूयात् सौदर्शनो वः प्रतिभटपरुषः पौरुषाय। वाणी पौराणिकीयं प्रथयति महितं प्रेक्षणं कैटभारेः शक्तिर्यस्येषु दंश्रा नख परसुमुखव्यापिने तद्विभूत्या कर्तुं यत्तत्त्वबोधो न निशितमतिभिर्नारदाद्यैश्च शक्यः दैवीं वो मानुषीं च क्षिपतु स विपदं दुस्तरामस्त्रराजः। रूढस्तारालवाले रुचिरदलचय श्यामलैः शस्त्रजालैः ज्वालाभिः सप्रवालः प्रकटितकुसुमो बद्धसङ्घैः स्फुलिङ्गैः प्राप्तानां पादमूलं प्रकृतिमधुरया छायया तापहृद्वः दत्तामुद्दोः प्रकाण्डः फलमभिलषितं विष्णुसङ्कल्पवृक्षः धाम्नामैरम्मदानां निचयमिव चिरस्थायिनां द्वादशानां मार्ताण्डानां समूढं महयिव बहुलां रत्नभासामिवर्थिम् अर्चिस्सङ्घातमेकीकृतमिव शिखिनां बाडभाग्रेसराणां शङ्कन्ते यस्य रूपं स भवतु भवतां तेजसे चक्रराजः। उग्रं पश्याक्षमुद्यत् भ्रुकुटि समुकुटं कुण्डलिस्पष्टदंष्ट्रौ चण्डास्त्रैर्बाहुदण्डैर्लसदनल समक्षौमलक्ष्योरुकाण्डं प्रत्यालीढस्थपादं प्रथयतु भवतां पालनव्यग्रमग्रे चक्रे सोकालकालेरितभट विकटाटोपलोपाय रूपम् चक्रं कुन्तं कृपाणं परसुहूतवहावं कुशं दण्डशक्ति शङ्खं कोदण्डपासौ हलमुसलगदा वज्रशूलांश्च हेति दोर्भिः सव्यापसव्यैर्दधतु लभलस्तम्भितारातिदर्पैः व्यूहस्तेजोभिमानी नरकविजयिनो जृम्भतां सम्पदेवः पीतं केसेरिपोरभ्यसृजिरधपदे संसृतेऽप्युत्कटाक्षं चन्द्राधःकारियन्त्रे वपुषि च दलने मण्डले च स्वराङ्कं हस्ते वक्त्रे च हेतिस्तबकितमसमं लोचने मोचने च स्तादस्तो कायधाम्ने सुरवरपतिशत्सेवितं दैवतं वः चित्राकारैः स्वचारैर्मितसकलजगज्जागरूकप्रतापः मन्त्रं तन्त्रानुरूपं मनसि कलयतो मानयन्नात्मगुह्यान् पञ्चाङ्गस्फूर्ति निर्वर्तितरिपुविजयो धामषण्णां गुणानां लक्ष्मीं राजासनस्थो वितरतु भवतां पुरुषश्चक्रवर्ती
अक्षावृत्ता भ्रमालान्यरविवरलुठ चन्द्रचण्डद्युतिनी ज्वालाजलावलीढ स्फुटदुटुपटले पाण्डुदिङ्मण्डलानि चक्रान्ताक्रान्तचक्राचल चलित महीचक्रवालार्तशेषाणि अस्त्रग्रावाग्रिमस्य प्रददतु भवतां प्रार्थितं प्रस्थितानि शूलं त्यक्तात्मशीलं शृणिरणुकघृणिः पट्टिस स्पष्टसादः शक्तिशालीनशक्तिः कुलिशमकुशलं कुण्ठधारः कुठारः दण्डश्चण्डत्वशून्यो भवति तनु धनुर्यत्पुरस्तात्सवस्थात् ग्रस्ताशेषास्त्रगर्वो रथचरणपतिः कर्मणेशार्मणय अक्षावृत्ता भ्रमालान्यरविवरलुठ चन्द्रचण्डद्युतिनी ज्वालाजलावलीढ स्फुटदुटुपटले पाण्डुदिङ्मण्डलानि चक्रान्ताक्रान्तचक्राचल चलित महीचक्रवालार्तशेषाणि अस्त्रग्रावाग्रिमस्य प्रददतु भवतां प्रार्थितं प्रस्थितानि शूलं त्यक्तात्मशीलं शृणिरणुकघृणिः पट्टिस स्पष्टसादः शक्तिशालीनशक्तिः कुलिशमकुशलं कुण्ठधारः कुठारः दण्डश्चण्डत्वशून्यो भवति तनु धनुर्यत्पुरस्तात्सवस्थात् ग्रस्ताशेषास्त्रगर्वो रथचरणपतिः कर्मणेशार्मणय